देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी
विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे।
ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे। ॐ देवेन्द्राणि नमस्तुभ्यं देवेन्द्रप्रियभामिनी विवाहं भाग्यम् आरोग्यं शीघ्रलाभं च देहि मे।